भेजते बेटा, सुना। हा, ओम आधारे मंडलाय नमः, ओम काले रुद्राय नमः, ओम मणिमंडलाय नमः, ओम हेमपीठनाय नमः, ओम धमधसाय नमः, अनसुम गम ज्ञानाय नमः, ओम भैं भैरयाय नमः, ओम ऐं यशजाय नमः, मुखे ओम अभिज्ञाय नमः, ओम यशलज्जाय नमः, ओम हृदय ओंताय नमः, ओम तत्पद्मसनाय नमः, ओम आनंद मंद कंद कंदाय नमः, ओम सतीबालाय नमः, ओम विकरा विकसराभ्यो नमः। पञ्चदः स्वदेशे भव सरित। ओम ऐं सरस्वती देव्या पञ्चामृतेन स्नानं। ओम आपो इष्टामयो भुवं तानो मे ददातनु मयि। वस्त्र वस्त्र।